श्रीमन्नारायणीयं दशकं 20 ऋषभयोगीश्वरचरितम्। प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेत्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा। अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्तमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधाबर्हिषि विश्वमूर्ते। नाभिप्रियायामथ मेरुदीप्यां त्वमंशतो भूर्ऋषभाभिधानः अलोकसामान्यगुणप्रभाव प्रभाविताशेषजनप्रमोदः। त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदं ते। इन्द्रस्त्वदुत्कर्षकृतादमर्षात् विवर्षनास्मिन्न जनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेन व्यददासु वर्षम्। जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा। न वा भवन्योगिवरा भवान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः। उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अधा जडोन्मत्तपिशाचचर्याम्। परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नां महीमहीनात्मरसाभिलीनः। शयुव्रतं गो मृगकाकचर्यां चिरं चलन्नाप्य परं स्वरूपं दवाहृताङ्गकुटकाचले त्वं तापान् ममापाकुरुवातनाथ। नारायणाखिलगुरो भगवान् नमस्ते।